विश्वानि देव सवितुर्दुर्दानि परासु वा यद्भद्रं तन्न आसु वा मनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् सुकृत् स्मरामः। वयं तावत् एकशेषप्रकरणे भवामः। तत्र एकशेषप्रकरणस्य आरम्भः अस्माभिः शब्दाधिकारेण पठितेन सूत्रेण कृतः। स्वरूपाणाम् एकशेष एकविभक्तौ। एकशेषप्रकरणमिदं तत्र अष्टाध्याय्याः प्रथमाध्यायस्य द्वितीयपादस्य चतुष्षष्टितमात् सूत्रादारभ्यते। एवञ्च रामौ रामाः इति पूर्वं पठिते उदाहरणे अत्र स्मृते। ततः वार्तिकं पठितं विरूपाणामपि समानार्थकानाम् इति। वक्रदण्डश्च कुटिलदण्डश्च वक्रदण्डौ कुटिलदण्डौ इति तत्र उदाहरणद्वयं दृष्टम्। ततः सूत्रम् आरब्धम्। वृद्धो योना तल्लक्षणश्चेदेव विशेषः। अस्मिन् सूत्रे पदच्छेदः, पदस्य अर्थः, वृद्धशब्दस्य विशिष्टः गोत्रार्थः, यूना इति तृतीयान्तपदयोगे तत्र तृतीयान्तं यत् पदं वर्तते तत्र सः इति अध्याहारद्वारा लभ्यते। तद्विनापि अत्र तृतीया विभक्तिः भवति सः युक्ते प्रधाने इत्यनेन। पुनश्च तल्लक्षण इति शब्दस्य पदच्छेदः, विशेषः नाम कः, एव शब्देन कः सूत्रार्थः लभ्यते इति सर्वेपि विचाराः अस्माभिः विचारिताः। युवसंज्ञा केन सूत्रेण भवति, गोत्रसंज्ञा केन सूत्रेण भवति, प्रकृते वृद्धशब्देन गोत्रशब्दः विवक्षितः, गोत्रसंज्ञा विवक्षिता, युवशब्देन च युवसंज्ञा विवक्षिता इति अस्माभिः विस्तरेण पठितम्। तत्र यूनासहोक्तौ गोत्रं शिष्यते। गोत्रयुव प्रत्ययमात्रकृतं चेत् तयोः कृत्स्नं वैरूप्यं स्यात् इति सूत्रार्थः दृष्टः, विस्तरेण दृष्टः। गार्ग्यश्च गार्ग्यायणश्च गार्ग्यौ इति च रूपस्य सिद्धिः कृता। तत्र अधुना प्रत्युदाहरणानि द्रष्टव्यानि वर्तन्ते। उदाहरणं तु प्रकृते एकमेव दत्तं, गार्ग्यश्च गार्ग्यायणश्च। तत्र च अस्माभिः तद् उभयोः प्रकृतिः समाना भवति, परन्तु प्रत्ययभेदः वर्तते। प्रत्ययभेदकारणात् प्रत्ययभेदे सत्येव तत्र गोत्रसंज्ञकः यः अस्ति तस्य एव शेषः भवति, स एव शिष्यते। तत्र गार्ग्य इत्यनेन एव शब्देन गोत्रसंज्ञकस्य तु अर्थग्रहणं भवत्येव, नाम गार्ग्यौ इति पदेन गोत्रसंज्ञकस्य अर्थस्य ग्रहणं तु भवत्येव, परन्तु तेनैव सह तत्र लुप्तस्य युवप्रत्यान्तस्य शब्दस्यापि ग्रहणं भवत्येव, अर्थबोधः भवत्येव। एवं खलु? अतः तत्र एकः न्यायः, यः शिष्यते सः लुप्यमानार्थाभिधायी इति। यः अवशेषः भवति, यस्य शेषः भवति, अथवा यस्य तत्र एकशेषत्वेन वयं परिगणनं कुर्मः, सः लुप्यमानस्य अर्थस्य अभिधायकः भवति। नाम लुप्यमानम् अपि अर्थं सः स्फोरयति। अतः प्रकृते अवशिष्टः गार्ग्य इति वृद्धसंज्ञकः शब्दः सः लुप्तस्य गार्ग्यायण
इति युव प्रत्यान्तस्यापि बोधं कारयति। अतः गार्ग्यौ इत्युक्ते सति गार्ग्यस्यापि ग्रहणं भवति, गार्ग्यस्यापि अर्थबोधो जायते, गार्ग्यायणस्यापि अर्थबोधो जायते इत्यर्थः। समीचीनम्। इति तत्र सूत्रे यद् उदाहरणमेकं दत्तं तस्य अस्माभिः विस्तरेण स्पष्टीकरणं कृतम्। कथञ्च सूत्रार्थः तत्र अन्वेति तत्सर्वमपि अस्माभिः विस्तरेण गतपाठे दृष्टम् अस्ति। इदानीं प्रत्युदाहरणानि पश्यामः। प्रत्युदाहरणान्यादाय पठितस्य विषयस्य स्पष्टता भवति। तत्र कथयति वृद्धः किम् इति। यूना सहोक्तौ गोत्रं शिष्यते इत्यत्र गोत्रं शिष्यते इति अर्थः खलु कृतः। नाम वृद्धः यः वर्तते सः एव अवशिष्यते। प्रकृते वृद्धशब्दस्य अर्थः तद्धितेषु चामादे तद्धितेष किमस्ति तद् वृद्धिर्यस्य चामादिस्तद्वृद्धम् इति तत्रत्यं वृद्धशब्देन अत्र न गृह्यते। वृद्धशब्दः प्राचां गोत्रम् इत्यस्य एव संज्ञा इति अस्माभिः गतपाठे विस्तरेण ज्ञातं। प्रकृते तर्हि गोत्रं यूनातलक्षणस्येदेव विशेषः इत्येव सूत्रं कुतः न कृतं, कुतः वृद्धो यूनातलक्षणस्येदेव विशेषः इति। तत्र वृद्धशब्दः प्राचां संज्ञा एव कुतः स्वीकृता इति एतस्य प्रयोजनमपि अस्माभिः गतपाठे दृष्टम्। विशेषेण तु तद्धितेषु स्फुटी भविष्यति। यः सिद्धान्तः एतेन परिज्ञाप्यते, अस्माकं कृते ज्ञाप्यते, नाम अपत्याधिकारादन्यत्र गोत्रग्रहणेन लौकिकं गोत्रमेव तत्र विवक्षितम् इति सिद्धान्तः यः एतेन ज्ञाप्यते, तस्य प्रयोजनं तत्र तद्धित प्रकरणे अस्माकं कृते स्फुटतया ज्ञातुं लप्स्यते। भवतु। इदानीं प्रत्युदाहरणे किं कथ्यते नाम तत् प्रत्युदाहरणमादाय एव चिन्तनं प्रचलति अस्माकं। वृद्धः किम्, वस्तुतः वृद्धः किम् इत्यस्य कः अर्थः अवगन्तव्यः अस्माभिः। गोत्रं किम्, यतः गोत्रशब्दार्थे गोत्रसंज्ञार्थे अत्र वृद्धशब्दः प्रयुक्तः वर्तते इति। समीचीनम्। अतः प्रकृते कथयति गर्गगार्ग्यायणम् इति। व्याख्यातारं पश्यन्तु। गर्ग्यश्च गार्ग्यायणश्च इति विग्रहः। गर्गसु गार्ग्यायणसु चार्थे द्वन्द्वः समासः प्रातिपदिकसंज्ञा सुब्लुक् गर्ग गार्ग्यायण इति अवशिष्यते। तत्र कथयति अत्र गर्गशब्दस्य गार्ग्यायणशब्दस्य च युवप्रत्ययमात्र कृतवैरूप्येऽपि गोत्रप्रत्ययान्तत्वाभावान् नैकशेषति भावः इति। नाम प्रत्ययगतं वैरूप्यम् अस्ति, अङ्गीकुर्मः, परन्तु कुतः यतः गर्गशब्दः तत्र पूर्वपदे गर्ग इति शब्दः वर्तते, गार्ग्यायण इत्यत्रापि मूलशब्दः गर्ग इत्येव। ततः तत्र गोत्रापत्यार्थे आदौ प्रत्ययः भवति, ततः युवार्थकः प्रत्ययः भवति, यतः अस्माभिः गते उदाहरणे विचारितं तद्वत् अत्रापि एवं खलु। अत्र गर्गशब्दस्य गार्ग्यायणशब्दस्य च युवप्रत्ययमात्रकृतवैरूप्येऽपि, नाम युवप्रत्ययमादाय वैरूप्यम् अस्ति, तथापि गोत्रप्रत्ययान्तत्वाभावात् नैकशेषति भावः। तथा पूर्वपदं यद् वर्तते अत्र गर्ग इति, तस्य गोत्रप्रत्ययान्तता नास्ति। एकशेषश्च कस्य उक्तः, नाम यः अवशिष्येत्, शेषः कस्य उक्तः, शेषः गोत्रसंज्ञकान्तस्य एव उक्तः, अथवा गोत्रप्रत्ययान्तस्य एव शेषः उक्तः, न तु युवप्रत्ययान्तस्य। अतः प्रकृतोदाहरण
प्रत्ययान्तं पदं तु वर्तते तत् किं गार्ग्यायण इति तत् कथं तदस्माभिः गते तद् उदाहरणे दृष्टं गते पाठे उदाहरणस्य सिद्धौ पठितम् खलु अतः प्रकृते युप्रत्ययान्तं पदं वर्तते परन्तु गोत्रप्रत्ययान्तं नास्ति गोत्रप्रत्ययान्तं यदि नास्ति तर्हि एकशेषः अथवा अवशेषः यस्य कस्यापि अत्र न भवति उभावपि शब्दौ यथावत् तिष्ठतः समीचीनम् अतः प्रकृते गर्गगार्ग्यायणौ इत्येव प्रयोगः भवति समीचीनम् यदि तु वृद्धः इति नोच्येत तर्हि सूत्रम् एतावदेव स्यात् किम् यूना तल्लक्षणश्चेदेव विशेषः तदा किं स्यात् तदा वृद्धसंज्ञकः अस्ति वा अथवा अवृद्धसंज्ञकः अस्ति नाम गोत्रसंज्ञा वृद्धसंज्ञको नाम गोत्रसंज्ञकः अस्ति वा नास्ति वा यः कोऽपि वा भवतु तत्र तस्य अवशेषः भविष्यति तस्य एकशेषः भविष्यति अतः प्रकृतेपि गर्गगार्ग्यायणौ इत्यनयोः गर्ग इत्येव अवशिष्टं स्यात् तेन गर्गौ इति एव अनिष्टः प्रयोगः स्यात् प्रयोगस्तु गर्गगार्ग्यायणौ इत्येव अपेक्षितः अतः अत्र गर्गशब्दस्य तत्र गोत्रप्रत्ययान्तत्वाभावात् एकशेषः न भवति अतः गर्गगार्ग्यायणौ इत्यत्र अगोत्रस्यापि गर्गशब्दस्य गोत्रप्रत्यय भिन्नान्तस्यापि तत्र एकशेषः यथा न स्यात् तस्य शेषः यथा न स्यात् तदर्थं तत्र वृद्धः इति पदं पठ्यते इति अर्थः प्रत्युदाहरणस्य समीचीनम् अस्तु अग्रे किं कथयति तत् पश्यन्तु अग्रिमं प्रत्युदाहरणं यूना किम् इति इदानीं विचारः करिष्यते यूना इति पदं युवन् शब्दस्य तृतीया विभक्तेः एकवचने यूना इति यत् पठितं येन युप्रत्ययान्तशब्दः बोध्यते सः किमर्थं पठितः चेत् ददाति प्रत्युदाहरणं कथयति किं गर्गगार्ग्यौ इति कथयति अत्र गर्गशब्दस्य गार्ग्यशब्दस्य च गोत्रप्रत्ययमात्रकृतवैरूप्येऽपि गोत्रप्रत्ययान्तः गार्ग्यशब्दः न शिष्यते कुतः यूना सहोक्त्यभावादिति भावः समीचीनम् प्रकृते एकः शब्दः प्रयुक्तः सामान्येन गर्गशब्दः इति अपरः शब्दः गार्ग्य इति शब्दः गर्गशब्दस्तु सामान्यः गार्ग्यशब्दः इति गोत्रापत्यवाचकः गोत्रप्रत्यान्तता तस्य वर्तते खलु गर्गादिभ्यो इत्यनेन सूत्रेण तत्र गोत्रापत्यार्थे ञ इति प्रत्ययः कृतः वर्तते अतः यदि यूना इति न उच्येत सूत्रम् एतावदेव उच्येत कियद् वृद्धो तल्लक्षणश्चेदेव विशेषः इति तर्हि सः वृद्धसंज्ञकः येन केन सः अपि तत्र द्वन्द्वे स्यात् नाम युवप्रत्ययान्तेन सह वा अथवा अयुवप्रत्ययान्तेन सह वा पठितः स्यात् सर्वविध अपि अवस्थायां तत्र गोत्रसंज्ञकस्य शेषः भविष्यति गोत्रसंज्ञकः तत्र अवशिष्यते यथा अत्रापि पश्यन्तु गर्गगार्ग्यायणो अत्र उत्तरपदं गर्गगार्ग्यौ इत्यत्र पश्यन्तु अत्र उत्तरपदं तु गोत्रसंज्ञकम् अस्ति गार्ग्य इति परन्तु पूर्वपदं यद् वर्तते गर्ग तस्य तत्र युवप्रत्ययान्तता नास्ति अतः युवप्रत्ययान्तता नास्ति इति कृत्वा तत्र गोत्रप्रत्ययान्तः गार्ग्य इति शब्दः शेषं न प्राप्नोति एकशेषभावं न प्राप्नोति नाम तदा एव तत्र गोत्रसंज्ञकस्य शेषः वक्तव्यः यदा तेन सह युवप्रत्ययान्तः शब्दः अपि पठ्यते यथा गार्ग्यश्च गार्ग्यायणश्च गार्ग्यौ इति गर्गश्च गार्ग्यौ च अथवा गर्ग्यश्च गार्ग्यश्च इत्यत्र एकशेषः न भवति कुतः
वृद्ध गोत्रसंज्ञकस्तु अस्ति एकः, परन्तु युवसंज्ञकः अपरः नास्ति इत्यतः। समीचीनम्। अतः यूना इति पदनिवेशः कर्तव्यः एव। युगपत् यत्र द्वन्द्वे एतौ द्वौ अपि भविष्यतः। एतौ द्वौ नाम युवप्रत्ययान्तः अपि च तत्र युवप्रत्ययान्तः किञ्च गोत्रप्रत्ययान्तः। वृद्धप्रत्ययान्तो नाम गोत्रप्रत्ययान्तः। तदा एव तत्र गोत्रप्रत्ययान्तस्य एकशेषः इत्यर्थः। समीचीनम्। इदानीम् अग्रे उच्यते तल्लक्षणः किम् इति पृच्छति। तल्लक्षणः इत्यनेन कः अर्थः अस्माभिः गृहीतः? सः लक्षणं यस्य सः तल्लक्षणम् इति खलु अस्माभिः पठितम्। सः नाम गोत्रप्रत्ययः। तच्छब्देन गोत्रप्रत्ययः अपि च युवप्रत्ययः। गोत्रप्रत्ययः युवप्रत्ययः लक्षणम् अर्थात् निमित्तं यस्य तल्लक्षणः बहुव्रीहि समासः तत्र। तेन कः सूत्रार्थः लब्धः? गोत्रयुवप्रत्ययमात्रकृतं चेत् तयोः कृतं वैरूप्यम्। उभय गोत्रयुवप्रत्ययमात्रकृतम् एव तयोः वैरूप्यं स्यात् इति। अतः तादृशम् अर्थं वक्तुं तत्र तल्लक्षणः इति पदं यत् सूत्रे पठितं तत् किमर्थं पठितं तस्य इदानीं पदकृत्यता अग्रे उच्यमाना वर्तते। न तस्य प्रयोजनम् इदानीं कथ्यमानं वर्तते इति कथयति। किं कथयति? अग्रे भागवित्तिकौ इति। तल्लक्षणः इति यदि सूत्रेण पठ्येत, सूत्रम् एतावदेव पठ्येत, कियत् वृद्धो यूना चेदेव विशेषः अथवा वृद्धो यूना एव विशेषः इति। तर्हि भागवित्तिकौ इत्यत्रापि एकशेषः स्यात् यस्तु नापेक्षितः। कथं तद् अग्रे पश्यन्तु। व्याख्याता तत्र बोधयन्नस्ति क्रमेण। भागवित्तिकौ इत्यत्र कथयति आदौ भागवित्तिक इत्यनयोः उभयोः अपि रूपसिद्धिविषये कथयति। भगवित्तस्य गोत्रापत्यं भागवित्तिः कश्चन वर्तते, तस्य नाम वर्तते भगवित्तः। तस्य भगवित्तस्य गोत्रापत्यं भागवित्तिः। समीचीनं। कथं रूपसिद्धिः? कथयति अत भगवित्त इत्यस्मात् शब्दात् अत इति पठिष्यते तद्धितेषु सूत्रं। तेन इति प्रत्ययः आदिवृद्धिः भागवित्त इ भत्वात् अकारलोपः भागवित्त इ भागवित्ति इति सिद्ध्यति। तर्हि भगवत्तस्य भगवित्तस्य गोत्रापत्यं भागवित्तिः इति। तत्र तस्मिन् अर्थे प्रकृते अति इत्यनेन इञ प्रत्ययः अपि भवति। गोत्रापत्यार्थे अपि भवति, सः अपत्यार्थे अपि भवति। तत्सर्वं तद्धितेषु स्पष्टी भविष्यति। समीचीनं। तर्हि भगवित्तस्य गोत्रापत्यं भागवित्तिः एष विषयः स्पष्टः। अग्रे कथयति भागवित्तेः सौवीरस्य अपत्यं युवा कुत्सितः। भागवित्तिकः नाम भागवित्तिः यः वर्तते सौवीरः। भागवित्तिः सौवीरः। तस्य अपत्यं युवा, परन्तु सः कुत्सितः। कुत्सितः नाम दुष्टः। भागवित्तेः युवा अपत्यं युवसंज्ञकस्य भवति। सर्वम् अग्रे स्पष्टी भविष्यति। उक्तमेव गतपाठे सामान्यतया उक्तमपि। युवा कुत्सितः भागवित्तिकः इति भवति। कथं सः शब्दः सिद्ध्यति चेत् भागवित्ति इत्यस्मात् शब्दात् वृद्धा ठक् सौवीरेषु बहुलम् इत्यनेन सूत्रेण ठक् इति प्रत्ययः क्रियते। भागवित्ति ठक् कित् अस्ति, आदिवृद्धि भवति पर्जन्योल्लक्षण न्याय द्वारा। यद्यपि भाग इत्यत्र आदौ एव आकारः वर्तते एवं खलु। अतः तत्र
भाग वित्ति इका इकारस्य लोपः भागवित्त इका भागवित्तिका सुसस्य ऋतु विसर्गे भागवित्तिकः इति सिद्ध्यति। समीचीनम्। कथयति अत्र भागवित्ति शब्दस्य भागवित्तिक शब्दस्य च अस्माभिः पश्यन्तु अग्रिमपङ्क्तेः पठनात् पूर्वम् अस्माभिः द्विविधः शब्दः निर्मितः भागवित्तिः भागवित्तिकः तयोः उभयोः भागवित्तिः इत्यत्र गोत्रापत्यार्थः वर्तते भागवित्तिकः इत्यत्र युव प्रत्ययः वर्तते। समीचीनम्। परन्तु तत्र युव प्रत्ययेन सह अन्यः अपि कश्चन अतिरिक्तः अर्थः अस्ति। कः? सौवीरस्य युवा कुत्सितः अपत्यं नाम युवा एव परन्तु कुत्सितः अपत्यं नाम सः युवा कुत्सितः दुष्टः। तदेव कथयति। अत्र भागवित्ति शब्दस्य अर्थात् गोत्रप्रत्ययेन निष्पन्नस्य भागवित्ति शब्दस्य अग्रे कथयति भागवित्तिक शब्दस्य अर्थात् युव कुत्सितार्थे युव प्रत्ययेन निर्मितस्य भागवित्तिक शब्दस्य च न गोत्र युव प्रत्यय मात्र कृतं वैरूप्यं तद्लक्षणम् इत्यनेन वैरूप्यं खलु तत्र उच्यते। नाम गोत्र युव प्रत्ययमात्र कृतं चेद् वैरूप्यम् इति अर्थः केन उच्यते? तल्लक्षणश्चेद विशेषः चेदेव तल्लक्षण इत्यनेन खलु उच्यते न वा? अतः प्रकृते गोत्र युव प्रत्यय मात्र नाम अनयोः गोत्र युव प्रत्यय मात्र कृतं वैरूप्यं नास्ति। कुतः कथयति अग्रे? कुत्सा सौवीरत्वकृतस्यापि वैरूप्यस्य सत्त्वात्। कुत्सा अपि च सौवीरत्वम् इति अर्थद्वयमपि तत्र अतिरिक्तं वर्तते। क्व युव प्रत्ययः यत्र कृतः वर्तते तत्र शुद्धः युव यः युव प्रत्ययः कृतः तत्र युव संज्ञायाः यः अर्थः भवति जीवति तु वंशे युवा सः अर्थः तु अस्ति एव परन्तु अतिरिक्तः अर्थः अपि तत्र वर्तते। सः कः? तदेव भागवित्तेः कीदृशस्य भागवित्तेः सौवीरस्य सौवीरस्य इत्यादि अर्थं सर्वमपि तद्धितेषु स्पष्टता भविष्यति। अपि च अतिरिक्तं किमुक्तं तत्र युवा कीदृशः युवा? कुत्सितः युवा नाम दुष्टः युवा इति। अतः अत्र सत्यं गोत्रसंज्ञकः प्रत्ययः वर्तते युवसंज्ञकः प्रत्ययः अपि वर्तते तथापि तत्र नाम गोत्र युव प्रत्ययमात्र कृतं वैरूप्यम् अत्र नाम अनयोः उभयोः अत्र भागवित्ति शब्दस्य भागवित्तिक शब्दस्य न गोत्र युव प्रत्ययमात्र कृतं वैरूप्यम् अत्र वर्तते तत्र अधिकमपि किञ्चित् वैरूप्यं वर्तते। किं कथयति? कुत्सा वीरत्व कृतस्यापि वैरूप्यम् अत्र वर्तते। अस्माकं कृते तु वैरूप्यं कयोः अपेक्षितं? गोत्र प्रत्ययान्ततायाः अपि च युव प्रत्ययान्ततायाः एव वैरूप्यम् अपेक्षितं। ततः अतिरिक्तः अपि यदि अर्थः तस्मिन् प्रत्यये अन्तर्भवति क्वचित् केनचित् प्रसङ्गे केनचित् सूत्रेण च तर्हि तत्र तादृशं वैरूप्यं न गृह्यते। तल्लक्षणः तर्हि सः तल्लक्षणत्वं न भवति तत्र तल्लक्षणत्वं न भवति इति कथयति। अतः अग्रे कथयति अतः गोत्र प्रत्ययान्तः भागवित्ति शब्दः न शिष्यते इति भावः। समीचीनं। यथा गर्गश्च गार्ग्यायणश्च इत्यत्र गार्ग्यश्च गार्ग्यायणश्च इत्यत्र गार्ग्यः इत्यत्र शुद्धः गोत्र प्रत्ययः आसीत् तत्र गोत्र प्रत्ययात् अधिकः अर्थः यः कोऽपि नासीत्। अपि च अत्र गार्ग्यायणः इत्यत्र शुद्धः युवसंज्ञकः प्रत्ययः आसीत् तावदेव अनयोः एव अपेक्षा अस्ति। तथा अतिरिक्तः अपि अर्थः यदि वर्तते तत्र तदा तादृश अर्थे सति तयोः वैरूप्यं न परिगण्यते तद्वैरूप्यं न परिगणयिष्यते इति भावः। अतः प्रकृते वयं पश्यामः यत् युव प्रत्यये सति तत्र कुत्सायाः कुत्साकृतार्थस्यापि वैरूप्यं वर्तते अपि च सौवीरत्वार्थस्यापि वैरूप्यं वर्तते। एतद् अतिरिक्तं वैरूप्यद्वयं वर्तते यस्य कारणात् प्रकृते एकशेषः न भवति।
केवलयोः शुद्धयोः गोत्र युवसंज्ञयोः एव वैरूप्यम् अपेक्षितम्, यथा गार्ग्यश्च गार्ग्यायणश्च इत्यत्र। अतः एव प्रकृते गोत्रप्रत्यान्तः यः वर्तते भागवित्ति शब्दः, तस्य सः न शिष्यते, तस्सः एकशेषत्वेन न लभ्यते इति। अतः प्रकृते द्वन्द्वः यथावत् तिष्ठति। अतः भागवित्तिकौ इत्येव प्रयोगः भवति। भागवित्ती इति एकशेषः न भवति गार्ग्यौ इतिवत्। यदि तु तल्लक्षणः इति निषेधः न कृतः स्यात् तर्हि तद् वैरूप्यं गोत्रसंज्ञके अपि च युवसंज्ञके एव तु युवसंज्ञके एव न, परन्तु ततः अपि अतिरिक्तेषु अर्थेषु सत्सु अपि यत्कीदृशमपि वैरूप्यं प्रत्यगतं स्यात् नाम सर्वविधे अपि वैरूप्ये तत्र एकशेषः भवति स्म, यथा प्रकृते अस्ति। प्रकृते युवसंज्ञा तु अस्ति, सत्यम् अङ्गीकुर्मः, परन्तु तेनैव सह अग्रे तत्र अन्यः अपि अर्थः कश्चन युक्तः भवति इति कारणात् प्रकृते एकशेषो न भवति इत्यर्थः। समीचीनम् इति तल्लक्षणग्रहणस्य प्रयोजनम् अवादीत्। इदानीं पृच्छति अग्रिमं प्रत्युदाहरणम्, अग्रिमम् अन्तिमं च प्रत्युदाहरणं प्रस्तौति। किं पृच्छति? कृत्सनं वैरूप्यं न तत्र कृत्सनं किम् इति पृच्छति। नाम कृत्सनम् इति अर्थः कुतः लब्धः? गतपाठे अस्माभिः पठितमासीत् चेत् एवकारद्वारा लब्धः, एव इत्यनेन एषोऽर्थः लब्धः। समीचीनम्। अतः पृच्छति कृत्सनं किम्, किमर्थं कृत्सनम् इति पठितम् इति। तत्र प्रत्युदाहरति किम्? गार्ग्यवात्स्यायनौ इति। नाम यत्किमपि अत्र वैरूप्यमपेक्षितं, कृत्सनमपि वैरूप्यं, तद् गोत्रयुवप्रत्ययमात्रकृतम् एव कृत्सनं वैरूप्यमपेक्षितम्। समीचीनम्। कृत्सनमिति यदि नाम एव इति शब्दः तत्र मूलेन पठ्येत, तेन कृत्सनमिति यः सूत्रार्थः आगतः तद् यदि न पठ्येत तर्हि गार्ग्यवात्स्यायनौ इत्यत्र आपत्तिः वर्तते। कथं वर्तते चेत् तस्य तर्हि क्रमेण व्युत्पत्तिः ज्ञातव्या। कथयति गर्गस्य गोत्रापत्यं गार्ग्यः, अस्तु अवगम्यते, पूर्वमपि सिद्धिः कृता। वत्स्यस्य गोत्रापत्यं वात्स्यः, गर्गादित्वात् यं क्व, गर्गशब्दादपि वत्स इति शब्दात् वत्स इति शब्दात् अपि गर्गशब्दात् यं गार्ग्यः इति सिद्ध्यति, वत्स शब्दात् यं वात्स्यः इति सिद्ध्यति। समीचीनम्। तत्र अग्रे कथयति गर्गादित्वाद्यं, उक्तमेव, अस्तु अग्रे आगच्छन्तु। वत्सस्यापत्यं युवा वात्स्यायनः। समीचीनम्। यत् वात्स्यायनः इत्यत्र आदौ वत्सशब्दात् अस्माभिः गोत्रापत्यार्थकः प्रत्ययः कर्तव्यः भवति, यं तद् गोत्राप्रत्यान्तात् युवसंज्ञकः प्रत्ययः भवति। अतः वत्सस्य तत्र अपत्यं युवा यः वर्तते सः वात्स्यायनः इति सिद्ध्यति। साक्षात् तथैव यथा अस्माभिः गतपाठे गार्ग्यायणः इत्यस्य रूपसिद्धिः कृता इति कथयति। वात्स्यायनः इत्यत्र कथयति ञञोश्च इति फक्, वात्स्य इति शब्दात्, अतः वात्स्यायनः इति सिद्ध्यति। फकः आयनेयीनीयः फडकजगां प्रत्यागनाक्तेन तत्र आयनादेशस्य वात्स्यायनः इति सिद्ध्यति। समीचीनम्। तर्हि प्रकृते पश्यन्तु, गार्ग्य इति शब्दः अस्ति, सः शब्दः गोत्रप्रत्ययान्तः वर्तते। वात्स्यायनः इति शब्दः गार्ग्यायण इति शब्दवत् युवप्रत्ययान्तः वर्तते। समीचीनम्। अतः अग्रे कथयति अत्र गार्ग्यशब्दस्य वात्स्यायनशब्दस्य च न गोत्रयुवप्रत्ययमात्रकृतं वैरूप्यम्,
नाम प्रकृते केवलं गोत्र युव प्रत्यय मात्र कृतं वैरूप्यम् एव नास्ति, अपितु कथयति अग्रे प्रकृति वैरूप्यस्य गोत्र युव प्रत्यय मात्र कृतत्वाभावात् इति। प्रकृति वैरूप्यम् अत्र वर्तते। एकत्र प्रकृतिः का वर्तते गर्ग, अपरत्र प्रकृतिः का वर्तते वत्स इति। अतः प्रकृति वैरूप्यस्य गोत्र युव प्रत्यय मात्र कृतत्वाभावात् इति। नाम भावः एषः, नाम प्रकृते अस्माकं कृते वैरूप्यं कयोः अपेक्षितम्, कृत्स्नं वैरूप्यं कयोः अपेक्षितम्। कृत्स्नम् अपि वैरूप्यम् अस्माकं कृते गोत्रसंज्ञकस्य अपि च तत्र युव प्रत्यान्तस्य, गोत्र प्रत्यान्तस्य युव प्रत्यान्तस्य च वैरूप्यम् अपेक्षितम्। अन्या प्रकृतिः तु समाना एव अपेक्षिता वर्तते। तर्हि प्रकृते अन्या प्रकृतिः या वर्तते सा तु भिन्ना भिन्ना वर्तते। गार्ग्यः गार्ग्यायणः इत्यत्र एका एव प्रकृतिः आसीत् गर्ग, अत्र तथा नास्ति। अत्र तु एका प्रकृतिः वर्तते गर्ग, अपरा प्रकृतिः वर्तते वत्स इति। अतः कथयति तद् पुनः पङ्क्तिं पश्यन्तु। अत्र गार्ग्यशब्दस्य वात्स्यायनशब्दस्य च न गोत्र युव प्रत्यय मात्र कृतं वैरूप्यं प्रकृतिवैरूप्यस्य गोत्र युव प्रत्यय मात्र कृतत्वाभावात् इति। नाम प्रकृतिवैरूप्यमपि अस्ति, प्रकृतिवैरूप्यात् परम् अत्र गोत्रयुव प्रत्ययोः वैरूप्यं वर्तते। अस्माकं कृते तु कृत्स्नं वैरूप्यं नाम प्रकृत्योः अपि वैरूप्यं नापेक्षितम्। अस्माकं कृते तु तत्र युवप्रत्ययस्य गोत्रप्रत्ययस्य एव वैरूप्यम् अपेक्षितम् अस्ति। प्रकृतिः यदि भिन्ना भिन्ना प्रकृतिभेदे सति तत्र गोत्र युव प्रत्ययानां प्रत्यान्तयोः यदि तत्र वैरूप्यम् अस्ति तर्हि तद् वैरूप्यम् अत्र नैव परिगणयिष्यते। तद्वैरूप्यं तदैव कार्त्स्येन परिगणयिष्यते यदि प्रकृते मूलप्रकृतिः या वर्तते तत्र वैरूप्यं न स्यात्। यतः गार्ग्यः गार्ग्यायणः मूलतः प्रकृति तत्र गर्ग इत्येव, एवं खलु। अत्र तु तथा न, अत्र एका प्रकृतिः गर्ग अपरा प्रकृतिः वत्स। अतः कारणात् प्रकृते तत्र एकशेषः न भवति। गोत्रसंज्ञकस्य गार्ग्य इत्यस्य तत्र शेषः न भवति। अन्यथा यदि कृत्स्नम् इति नोच्येत स च अर्थः एव इत्यनेन यः एवकारेण च यः अर्थः लब्धः सः यदि न उच्येत तर्हि तत्र यत्र प्रकृतिवैरूप्यं वर्तते तत्रापि एकशेषः गोत्रसंज्ञकस्य भवति स्म। अतः गार्ग्य वात्स्यायनौ इत्यनयोः गार्ग्य इत्यस्य एव एकशेषः प्राप्यते स्म, स तु नापेक्षितः। समीचीनम्। अतः प्रकृते कृत्स्नम् इति पदस्य वर्तते चारितार्थ्यम् इति। समीचीनम्। इति एषः विषयः अत्र उक्तः। एतावत्पर्यन्तं सूत्रस्थः विचारः अपि समाप्तिं गच्छति। इतः परं वयम् अग्रिमं सूत्रं पठामः। समीचीनम्। अग्रिमं सूत्रं भवति एवं। कथं? स्त्री पुंवच्च इति। साक्षात् अष्टाध्याय्याम् अग्रिमं सूत्रम् इदमेव। सर्वाणि सूत्राणि क्रमशः व्याख्यास्यन्ते। तत्र कथयति स्त्री इति प्रथमा विभक्तेः एकवचनम् अस्ति। पुंवत् इति अव्यय पदं वर्तते। वति प्रत्ययान्ताः अव्ययत्वं भजन्ते। च इति अव्यय पदं वर्तते। स्त्री पुंवच्च इति। वृद्धो यूनातल्लक्षणश्चेदेव विशेषः समग्रमपि अत्र आगच्छति, अनुवृत्तितया आयाति। तत्र च अस्माभिः सूत्रं पठितं येन एकशेषप्रकरणस्य आरम्भः एव भवति। स्वरूपाणाम् एकशेष एकविभक्तौ। ततः एकशेष इति
पदस्य एकदेशः शेषः इति अनुवर्तते। समीचीनम्। किं कथयति व्याख्याता तं पश्यामः, व्याख्यातारं पश्यामः। कथयति वृद्धो यूना इत्यनुवर्तते, नाम तत् सर्वमपि सूत्रम् अनुवर्तते, सः विचारः अस्माभिः विचारितः एव। अग्रे कथयति वृद्धेति स्त्रीलिङ्गेन विपरिणम्यते। पूर्वं वृद्धः इति पुल्लिङ्गेन पठितं खलु, तद् अत्र स्त्रीलिङ्गत्वेन तस्य विपरिणामः भवति। कुतः? प्रकृते स्त्री इति शब्दविषये उच्यमानम् अस्ति, अतः। समीचीनम्। अग्रे कथयति तदाह, नाम सूत्रार्थम् आह। सूत्रार्थं पश्यन्तु कथं कृतः। यूना सहोक्तौ वृद्धा स्त्री शिष्यते तदर्थश्च पुंवत् इति। व्याख्याता किं कथयति? गोत्र प्रत्यान्तः स्त्रीवाचकः शब्दः शिष्यते इति भावः। वृद्धशब्देन गतसूत्रे किं गृहीतम् इति गोत्रं गृहीतं। गोत्र प्रत्ययान्तः शब्दः गृहीतः वृद्धशब्देन, अतः प्रकृते वृद्धा इत्यनेन अपि गोत्र प्रत्यान्तः शब्दः एव ग्राह्यः, परन्तु स्त्रीलिङ्गे इत्यस्य विशेषः। गोत्र प्रत्ययान्तः स्त्रीवाचकः शब्दः शिष्यते इति भावः। समीचीनम्। तत्र कथयति स्त्रीत्वस्य वैरूप्यकारणस्य अधिकस्य सत्वात् पूर्वेण अप्राप्ते वचनमिदम्। तर्हि पूर्वेणैव सूत्रेण प्रकृते किं एकशेषः भवितुं नार्हति वा चेत् न। कुतः? नाम तत्र वैरूप्ये स्त्रीत्वम् एकम् अधिकं कारणं भवति। अस्माकं कृते तु प्राक्तनसूत्रे अस्माभिः पठितं प्रकृतिः समाना, वैरूप्यं गोत्रसंज्ञकस्य अपि च युव गोत्रप्रत्यान्तस्य अपि च युवप्रत्यान्तस्य एव वैरूप्यम् अपेक्षितम् इति तत्र उक्तम्। अन्यत् सर्वं समानम् अपेक्षितम्। अत्र तु प्रत्ययोः वैरूप्यं भविष्यति, द्रक्ष्यामः वयम् उदाहरणे, परन्तु एकम् अधिकं वैरूप्यं तत्र किं नाम स्त्रीत्वम्। एकस्मिन् पदे स्त्रीत्वार्थाधिक्यं भविष्यति। अतः गतसूत्रेण कथयति स्त्रीत्वस्य वैरूप्य कारणाधिक्यस्य सत्वात् पूर्वेण अप्राप्ते वचनमिदं। नाम प्राक्तनसूत्रेण न प्राप्यते स्म, अतः इदं वचनम् आरभ्यते। पुनः सूत्रार्थं पश्यन्तु। यूना नाम यू प्रत्यान्तेन सह उक्तौ यदा उक्तिः क्रियते समासादिषु द्वन्द्वादिषु इति, तदा वृद्धा स्त्री शिष्यते नाम गोत्र प्रत्यान्तः शब्दः यः स्त्रीलिङ्गे सः तस्य अवशेषः भवति। तदर्थश्च पुंवत्, अपि च सः स्त्री प्रत्यान्तशब्दः पुंवद्भावमपि प्राप्नोति इत्यर्थः। समीचीनम्। तर्हि इदानीम् अग्रे किं कथयति तत् पश्यन्तु। तदर्थ इति सत्यं तदर्थश्च पुंवत् इत्यस्य व्याख्यानं कुर्वन् अस्ति। किं व्याख्याता कथयति तस्य शिष्यमाणस्य स्त्रीवाचक गोत्र प्रत्ययान्तस्य अर्थः पुमान् इव स्यादित्यर्थः। तस्य शिष्यमाणस्य नाम यः शिष्यते स्त्रीवाचक गोत्र प्रत्यान्तस्य कः अवशिष्यते, कस्य अवशेषः उच्यते? स्त्री प्रत्यान्तकस्य गोत्र प्रत्यान्तस्य पुमान् इव स्यादित्यर्थः। नाम तस्य अर्थः पुमान् इव स्यादित्यर्थः। अर्थात् सरलया भाषया वक्तुं चेत् सः पुंवद्भावं प्राप्नोति इत्यर्थः। तस्य अर्थः पुमान् इव स्यात् इति कोऽर्थः? पुंवद्भावः तस्य भवति इत्यर्थः। अस्तु, उदाहरणे इतोपि स्पष्टी भविष्यति विषयः। कथयति गार्गी चेति उदाहरणं कथयति। मूले पश्यन्तु। गार्गी च गार्ग्यायणं च गर्गाः इति तत्र बहुवचनस्थः प्रयोगः प्रदत्तः। समीचीनम्। काचित् गार्गी अस्ति, कौचन गार्ग्यायणौ स्तः, तयोः अयं समासः क्रियमाणः वर्तते।
अतः अत्र विशिष्टा व्यवस्था एकशेषव्यवस्था अस्माभिः पठ्यमाना वर्तते, अवधानेन श्रोतव्या। एवं खलु? कथयति गर्गस्यापत्यं स्त्री इत्यर्थः। कस्य अर्थः? गार्गी इत्यस्य। गार्गी इत्यस्य कः अर्थः? गर्गस्य अपत्यं स्त्री इति, नाम गर्गस्य पुत्री इत्यर्थः। कथयति गर्गादिञन्तात् ञश्च इति ङीप्। एवं खलु? तत्र गर्गादिभ्यो ञ इति। तत्र गर्गस्य गोत्रापत्यं स्त्री इति वक्तव्यम्। पत्यमपि गोत्र संज्ञकमेव इति कृत्वा प्रकृते गर्गस्य गोत्रापत्यं स्त्री इति वक्तव्यं वस्तुतः। यतः अतः एव तस्य गोत्राप्रत्यन्तता सेत्स्यति किल, अन्यथा कथम्? एकं फुट्नोट् यच्छन्नस्मि। गोत्राप्रत्यन्तत्वम् अस्तु, भवतु, जातम्। अस्तु, अग्रे। सा गार्गी भवति। अतः कथयति गर्गादियन्तात् ञश्चेति ङीप्। गर्गादिभ्यो ङ इत्यनेन तत्र ञञ् प्रत्ययः क्रियते, गार्ग्य इति शब्दः विधीयते। ततः ञञश्च इत्यनेन सूत्रेण ङीप् इति विधीयते। अस्माभिः स्त्रीप्रत्ययप्रकरणे इदं सूत्रं एतस्य रूपस्य सिद्धिः कृता वर्तते, भवन्तः स्मरेयुः इति अहं भावयामि। समीचीनम्। अतः तर्हि तत्र यकारस्य लोपः भवति। सा लोपव्यवस्था अपि अस्माभिः स्त्रीप्रत्ययप्रकरणे पठिता आसीत्। हलस्तद्धितस्य इति प्रायः सूत्रम् आसीत्, अहं स्मरामि, भवन्तः अपि पश्येयुः एकवारं। किम् अवशिष्यते? गार्ग ईगार्गी इत्येव अवशिष्यते यकारस्य लोपे सति। समीचीनम्। अग्रे कथ्यते गार्ग्यायणौ चेति विग्रहः कृतः खलु, तस्यैव रूपसिद्धिं कथयन्नस्ति। नाम गार्गी इत्यस्य गोत्रापत्यत्वं कथम् इति उक्तवान्। इदानीं गार्ग्यायणौ इत्यस्य युव प्रत्यान्तता विषये अग्रे उच्यते। कथयति गर्गाज्जयन्तात्। गर्गशब्दादादौ गोत्रापत्यार्थे ञञ्, ततः युव प्रत्यान्तार्थे अत्र ञञोश्चति फक् इति कथयन्नस्ति। गर्गाज्ञयन्तात् यून्यपत्ये ञञोश्चेति फक् प्रत्ययः भवति इत्यर्थः। अतः गार्ग्यायण, गार्ग्यायण शब्दः अस्माकं कृते नूतनः, प्रथमे उदाहरणे एव अस्य सिद्धिः कृता आसीत्। तत्र एकवचने, अत्र द्विवचने अस्ति, एतावानेव विशेषः। अतः प्रकृते तत्र गार्ग्यायणौ इति उच्यते। समीचीनम्। कथम अलौकिक विग्रह? गार्गी सु, गार्ग्यायण औ, चार्थे द्वन्द्वः इत्यनेन समासः, प्रातिपदिक संज्ञा सुबलुक, गार्गी गार्ग्यायण इति अवशिष्टम्। कथयति अत्र स्त्रीत्वकृतवैरूप्याधिक्ये अपि प्रकृते नाम अङ्गीकुर्मः। गार्गी इत्यत्र मूलशब्दः गर्गः, गार्ग्यायणी इत्यत्रापि गर्गः, परन्तु गार्गी इत्यत्र स्त्रियः अर्थस्य आधिक्यं वर्तते। नाम स्त्रीत्वकृतवैरूप्याधिक्ये अपि गोत्रप्रत्यान्तः स्त्रीवाचकः गार्गी शब्दः शिष्यते सूत्रारम्भसामर्थ्यात्। स्त्री पुंवच्च गतसूत्रेण न सिद्ध्यति स्म। कुतः? गतसूत्रेण प्रातिपदिकभेदः आगच्छति स्म, अथवा अर्थाधिक्याभेदः वैरूप्याधिक्यत्वम् आयाति स्म गतसूत्रस्य कृते। क्व आयाति स्म? किम् अस्ति एव। क्व? गार्गी इत्यत्र स्त्रीत्वाधिक्यं तत्र वर्तते, अतः वैरूप्यता वर्तते। अतः आरम्भसामर्थ्यात् एतेन सूत्रेण तत्र गार्गी शब्दः सिद्ध्यति। स्त्री पुंवच्च कथयति सः पुंवत्, अपि च पुंवद्भावोऽपि भवति। गार्गी इति अस्ति, पुंवद्भावः यदि कृतः तर्हि तत्र ञयश्च इत्यनेन कृतः ङीपपि निवर्तते। अतः तत्र गर्ग इत्येव अवशिष्यते पुंवद्भावे सति। समीचीनम्। यतः
पुंवद्भावे सत्येव तत्र नाम ङीपि सति गार्ग्य इत्यस्मात् शब्दात् खलु अस्माभिः ङीप् कृतः, तथा अस्माकं यकारस्य अस्माभिः लोपः कृतः। समीचीनम्। अतः तत्र गर्ग इति शब्दः अवशिष्यते। यद्यपि गार्गी इति अवशिष्यते, सत्यं गार्गी इति एतस्य अवशेषः भवति, सत्यं सत्यं। गर्गशब्दः कुतः आगतः इति कश्चन मम बुद्धौ संशयः जातः आसीत्, पुनः वदामि। अत्र गोत्रप्रत्ययान्तः शब्दः कः? गार्गी इति अस्ति खलु, समीचीनं। तस्य एकशेषः केन? सूत्रेण। केन? स्त्री पुंवच्च इत्यनेन। अस्तु, तस्य पुंवद्भावः अपि उक्तः। अस्तु, गार्गी इति शब्दस्य पुंवत्वे किं रूपं भविष्यति? गर्ग इत्येव खलु। अतः पुंवत्वेन तत्र गर्ग इति लभ्यते। समीचीनं। कथयति तर्हि गर्ग इति लब्धम्। एते बहवः सन्ति, गार्गी एका, द्वौ गार्ग्यायणौ। अतः बहुवचनस्थः प्रत्ययः एव अत्र एक इतरेतर योगद्वन्द्वस्य एकशेषे बहुवचनस्थः एव प्रत्ययः जस् इति उत्पद्यते। गर्ग जस्, गर्गास् पूर्वसवर्णादिकं कृत्वा रामाः इति यथा तद्वत् गर्गाः इति प्रयोगः भवति इत्यर्थः खलु। कथयति तर्हि ञञ् कुतो न श्रूयते इत्यतः क्व? नाम गार्गी इत्यस्य पुंवद्भावः कृतः, तर्हि गर्गादिभ्यो ञञ् यः ञञ् विहितः सः कुत्र गतः? सत्यं, या मम मनसि जिज्ञासा जाता आसीत् तस्याः समाधानम् अधुना उच्यमानं वर्तते। गर्गशब्दः सत्यं, गार्गी इत्यस्य गर्गशब्दः पुंवद्भावेन लब्धः, परन्तु कथं लब्धः? गार्गी इत्यत्र तु ञञ् अपि कृतः आसीत् खलु, अनन्तरं तत्र इकारस्य लोपः कृतः भवतु नाम, परन्तु पुंवद्भावे यदा तस्य प्रवृत्तिः कृता तर्हि सः ञञ् क्व गतः? स्त्रीत्वं यदि निवृत्तं तर्हि सः ञञ् अपि निवृत्तः इति कथम्? स्त्रीत्वे निवृत्ते सति तत्र ञञः अपि निवृत्तिः स्यात् इति तु नास्ति खलु। यतः गार्ग्यशब्दात् तत्र ङी प्रत्ययः कृतः वर्तते। ङीपि सति एव तत्र हलस्तद्धितस्य इत्यस्य प्रवृत्त्या यकारस्य लोपः क्रियते, गार्गी इति प्रयोगः साध्यते। परन्तु अत्र स्त्रीत्वम् एव यदि निवृत्तं, ङीपेव यदि निवृत्तः, तर्हि यकारलोपः, ञञः यकारलोपः अपि कुतः तत् पृच्छति। तर्हि ञञ् कुतः न श्रूयते इत्यतः किम् आह? अस्त्रियामिति मूले उक्तवान्। किम्? अस्त्रियाम् इत्यनुवर्तमाने ञञञोश्च इति लुक् पठिष्यते अग्रे। ञञोश्च इति सूत्रम् कथयति उपलक्षणमिदम्, इदं ज्ञापकम्। कथयति तद्राजस्य बहुषु तेनैवा स्त्रियाम् इत्यतः अस्त्रियाम् इति अनुवर्तते। तेनैव इति नाम किमुक्तम्? नाम तद्राजस्य बहुषु तेनैव स्त्रियाम् इत्यत्र अस्त्रियाम् इत्यनुवर्तते। किं सूत्रं प्रति? ञञोश्च इति। अतः तेनैव इति नाम अस्त्रियाम् इति पदेन अनुवर्तमानेन पदेन एव इति। बहुष्व इति चानुवर्तमाने सति नैव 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 कथयति तेनैव इति न। पश्यन्तु, तद् गतसूत्रं पठन्तु। तद्राजस्य बहुषु तेनैव स्त्रियाम्, तेनैवास्त्रियम् इत्यत्र ऐकारस्य मात्रा किञ्चित् तत् टङ्कणवशात् गता वर्तते, तां सम्यक् कुर्वन्तु। अस्तु, तद्राजस्य बहुषु तेनैवास्त्रियाम् इत्यतः अस्त्रियाम् तेनैव इति बहुष्व इति च अनुवर्तमाने सति इत्यर्थः इति। नाम अस्त्रियाम् इत्येव नानुवर्तते, तस्मात् सूत्रात् तद्राजस्य बहुषु तेनैवास्त्रियाम् इत्यस्मात् अस्त्रियाम् इत्यनुवर्तते, तेनैव इति अनुवर्तते, बहुषु इति अनुवर्तते, तद्राजस्य इति एकं नानुवर्तते। कुत्र? ञञोश्च इत्यत्र सतीत्यर्थः। कथयति एतेन पुंवद्भावस्य प्रयोजनम् उक्तम्। नाम अस्त्रियाम् इति पदेन पुंवद्भावस्य प्रयोजनम् उक्तम्। नाम ञञ् गर्ग इति नाम एकशेषः कृतः गार्गी, तस्य पुंवद्भावः कृतः यदा, तदा पुंवद्भावे तत्र ञञ् इति कुतः न श्रूयते इति खलु जिज्ञासा जायते। ञञः श्रवणं कुतः न जातः? सः श्रूयेत खलु।
इत्येतत् तत्र उच्यते तत्र ञयोश्च इत्यनेन लुक् भवति एवं खलु। तर्हि लुक् तेन तु अस्त्रियामेव खलु लुक् क्रियते। सत्यम् अस्त्रियामेव लुक् क्रियते केन नाम स्त्रीलिङ्गे न क्रियते इति केन ञयोश्च इत्यनेन सूत्रेण अस्त्रियामेव लुक् क्रियते। सत्यं तेन अस्त्रियामेव लुक् क्रियते अतः एव स्त्री पुंवच्च इत्यनेन सूत्रेण प्रकृते पुंवद्भावः विधीयते। यः यूनासः उक्तौ या वृद्धा स्त्री शिष्यते तस्याः पुंवद्भावः अत्र क्रियते। अतः पुंवत्वे सत्यव अस्त्रियाम् इति अनुवृत्तौ सत्यां ञयोश्च इत्यस्य सूत्रस्य प्रवृत्तिः भवति इत्यर्थः। समीचीनम्। अतः उक्तम् एतेन पुंवत् इत्यस्य प्रयोजनम् उक्तं नाम सूत्रे विद्यमानस्य पुंवत् इत्यस्य किं प्रयोजनं पुंवद्भावः कुतः अत्र विहितः तत्र ञयोश्च इत्यस्य प्रवृत्तिः यथा स्यात् पुंवद्भावात् परं तत्र ञयः लुक् यथा स्यात्। यदि पुंवद्भावः न क्रियेत तर्हि तत्र गार्गी इत्यत्र तु ञयः लोपः भवितुं नार्हति स्म अस्त्रियाम् इति अनुवृत्तिद्वारा। अतः अस्त्रियामिति अनुवृत्तिद्वारा अत्र पुंवत् इत्यस्यापि प्रयोजनं कथयन् अस्ति कः ग्रन्थकारः कथयति गार्गी च गार्ग्यायणश्च इति विग्रहस्तु न दर्शितः। इदानीम् अग्रिमः विचारः गर्गाः इति तु साधितम् अग्रे इतोपि अत्र किञ्चित् चर्च्यमानं वर्तते। नाम तत्र गार्गी गार्ग्यायणश्च विग्रह कथं दर्शितः गार्गी च गार्ग्यायणौ च न तु गार्गी च गार्ग्यायणश्च। नाम उत्तरपदम् अत्र द्वन्द्वस्थम् उत्तरपदम् एकवचनेन दर्शितम् द्वन्द्वस्थम् उत्तरपदम् अत्र बहुवचने दर्शितं वर्तते। गार्ग्यायणः गार्ग्यायणौ इति मूले तत्रापि प्रयोजनमस्ति तत्रापि तत्र विशिष्टं प्रयोजनमस्ति इति विग्रहस्तु न दर्शितः। कथयति तथा सति नाम यदि एवमेव विग्रहः दर्श्यते स्म गार्गी च गार्ग्यायणश्च इति तथा सति अबहुत्वात् ञयः लुगभावे एवं खलु ञयः लुक् न भवति स्म अबहुत्वात् एतत् बहुषु बहुवचने एव तत्र लुक् क्रियते ञयः केन ञयोश्च कुतः तद्राजस्य बहुश्रुतेनैवास्त्रियाम् इत्यतः बहुश्रुतेनैवास्त्रियाम् इत्येतस्य सूत्रभागस्य अनुवर्तनेन। अतः कथयति ध्यानेन शृण्वन्तु तथा सति अबहुत्वात् नाम गार्ग्यायणः इत्येव उच्यते तर्हि अबहुत्वात् नाम बहुत्वाभावात् द्वौ एव स्तः तत्र बहवः कुत्र सन्ति ञयः लुक् न स्यात् नाम पुंवद्भावः यदा कृतः गार्गी इत्यस्य तदा ञयः लुक् न स्यात् लुगभावे सति पुंस्त्वे स्त्रीत्वे च रूपं तुल्यं किं गार्ग्यौ इति। समीचीनम् अवगम्यते। पश्यन्तु द्विवचने तु ञयः लुक् न भविष्यति तर्हि पुंवद्भावं कुर्वन्तु। पुंवद्भावः यदि कृतः तर्हि तत्र ञयः लुक् नास्ति शब्दः कः वर्तते गार्ग्य इत्येव वर्तते। द्विवचने गार्ग्यौ इति प्रयोगः भवति स्म एवं खलु। पुंवद्भावः यदि नापि कृतः तर्हि शब्दः कः आसीत् गार्गी इति अस्ति न पुंवद्भावः तु भवति एव परन्तु एकः विचारः उच्यते यदि नापि क्रियते गार्गी इत्यस्ति गार्गी इत्यस्य प्रथमाविभक्ते द्विवचने किं रूपम् इत्येतत् गार्ग्यौ इत्येव रूपवैचित्र्यमेव न स्यात् एवं खलु। तथा सति पुंवत्वे पुंस्त्वे स्त्रीत्वे च रूपं तुल्यं गार्ग्यौ इति गार्ग्य शब्दस्य द्विवचने गार्ग्यौ गार्गी शब्दस्यापि द्विवचने गार्ग्यौ इत्येव नदी शब्दवत् रूपाणि तत्र पुंवत्वं निरर्थकं स्यात्। द्विवचनस्य एव चर्चा यदि क्रियते तर्हि पुंवत्वस्य प्रयोजनं किं प्रयोगस्तु गार्ग्यौ इत्येव अपेक्षितः द्विवचने। अतः पुंवद्भावस्य प्रयोजनं किं स्यात् अतः प्रयोजनमस्ति बहुत्वे अस्ति। बहुत्वे तत्र यदि पुंवद्भावः न क्रियेत तर्हि गर्गाः इति प्रयोगः न श्रूयेत गार्ग्यः इति प्रयोगः श्रूयेत स तु अनिष्टः। प्रयोगः अपेक्षितः बहुवचने गर्गाः इत्येव। अतः प्रकृते विचिन्त्य तत्र विग्रहः दर्शितः ग्रन्थकारेण अपि च तादृशं विग्रहं प्रदर्श्य सूत्रे पुंवद्भावस्यापि प्रयोजनं स्फुटतया उक्तं ग्रन्थकारेण इत्यर्थः।
समीचीनम् इति एतत् सूत्रगतः विशेषः। अग्रे इदानीं कथयति उदाहरणान्तरमाह। अन्यद् उदाहरणमपि ददाति एकं। मन्ये गते उदाहरणे भवतां स्पष्टता स्यात्। इदानीम् अत्रापि अग्रिमे उदाहरणेपि क्लेशाय विषयः न भविष्यति। किं कथयति? दाक्षी चेति मूले उक्तं किं? दाक्षी च दाक्ष्यायणश्च दाक्षी इति। दाक्षी इति यत् शब्दः निर्मितः वर्तते सः द्विवचनस्थः शब्दः वर्तते। तत् पठित्वा ज्ञास्यते। अस्तु, कथयति दक्षस्य गोत्रापत्यं स्त्री दाक्षी। अत्र सम्यक् उक्तवान्। अतः पूर्वमपि तत् सम्यक् कुर्वन्तु यत्र मया उक्तमासीत्। किम् गार्गी इति शब्दविषयतः उपरि गर्गस्य अपत्यं स्त्री इति साक्षात् तथा न वक्तव्यम्। गर्गस्य गोत्रापत्यं स्त्री इति कुर्वन्तु, तत्र करेक्शन् कुर्वन्तु। अस्तु, तर्हि अत्र आगच्छन्तु। अत्र सम्यक् उक्तवान् अस्ति। दक्षस्य गोत्रापत्यं स्त्री दाक्षी। समीचीनम्। कथं सिद्ध्यति चेत् कथयति तत्र अत इत्यनेन इ प्रत्ययः क्रियते गोत्रापत्यार्थे। अतः का स्थितिः जायते? दक्ष इ ङित्वात् आदिवृद्धिः दाक्षी इति मूलशब्दः सिद्धः भवति। ततः इतो मनुष्यजातेः सूत्रं पठितमस्ति अस्माभिः। कुत्र? स्त्रीप्रत्ययप्रकरणे। तेन प्रकृते ङीष् भवति। इदं तत्त्वं वर्तते दाक्षी इत्यस्य इत्यतः। अतः दाक्षी इ सवर्णदीर्घत्वेन भत्वात् इकारलोपेन दाक्षी सोः हल्ङ्यादिनलोपः दाक्षी इति प्रयोगः सिद्ध्यति। समीचीनम्। इति तु दाक्षी इत्यस्य रूपसिद्धिम् अभाणीत्। ततः परं दाक्षायणः इति पठन्तु। दाक्षायणः, दाक्षी च दाक्षायणः इति खलु। अत्र यु प्रत्यान्तता वर्तते। यु प्रत्यान्तम् इदं रूपं। तत्र कथयति दक्षस्य अपत्यं पुमान् दाक्षिः। समीचीनम्। तस्य अपत्यं युवा दाक्षायणः। समीचीनम्। दक्षस्य अपत्यं पुमान् दाक्षिः। अत्रापि गोत्रापत्यमिति कर्तव्यम्। तस्य अपत्यं युवा दाक्षायणः। तत्र दाक्षी इति शब्दात् कथयति अग्रे ञञोश्चेति फक्। तेन फक् प्रत्ययः। दाक्षी फ स्थाने आयनादेशः। दाक्षी आयन भत्वात् इकारलोपः दाक्ष आयन दाक्षायन अणत्वं दाक्षायणः इति प्रयोगः सिद्ध्यति। अस्य युवप्रत्यान्तत्वं वर्तते अथवा युवप्रत्यान्तता वर्तते अथवा युवप्रत्ययान्तः अयं शब्दः। अग्रे आयान्तु। दाक्षी च दाक्षायणश्च इति विग्रहे दाक्षी शब्दः शिष्यते। समीचीनम्। यथा पूर्वं तद्वदेव अत्रापि। केन? स्त्री पुंवच्च इत्यनेन कथयति तस्य पुंवत्वे सति ङीषो निवृत्तौ दाक्षि शब्दात् प्रथमा द्विवचने दाक्षी इति भवति। समीचीनं। दाक्षी इति प्रयोगः भवति। अत्र एकवचनान्ततया एव तत्र रूपं स्वीकृतम्। यथा अत्र तादृशाः प्रसङ्गाः न सन्ति यथा गतसूत्रे आसन्। समीचीनम्। अतः किं दाक्षी इति भवति। समीचीनम्। अत्र तल्लक्षणश्चेदेव विशेषः इत्यपि अस्तु अग्रे भिन्नः विषयः। तर्हि पुंवद्भावेन दाक्षी इति यः प्रयोगः अस्माभिः साधितः वर्तते द्विवचने अस्ति सः प्रयोगः। कः? दाक्षी च दाक्षायणश्च दाक्षी इति स च प्रयोगः दाक्षी इति इकारान्तस्य पुल्लिङ्गे प्रथमाविभक्ते द्विवचने वर्तते हरिवत्। कुतः? यतः तत्र द्विवचनान्ततया एव विग्रहः प्रदर्शितः वर्तते। समीचीनम्। अग्रे कथयति अत्र तल्लक्षणश्चेदेव विशेषः इत्यपि अनुवर्तते इति कश्चन अन्यः विचारः उच्यमानः वर्तते। ततश्च भागवित्ती भागवित्तिकश्च उभयोरपि रूपसिद्धिः अस्माभिः पूर्वं कृता वर्तते। गार्गी च वात्स्यायनश्च इत्यत्र न भवति।
यथा पूर्वं प्रत्युदाहरणचर्चा अस्माभिः कृता। क्व भागवित्ति भागवित्तिकौ तत्र तल्लक्षणः किम्? अतः तस्य अत्रापि अनुवृत्तिः वर्तते। अतः भागवित्ति भागवित्तिकश्च गार्गी गार्ग्यायणश्च इति प्रकृते अतिरिक्तार्थ अथवा भिन्न प्रकृति सत्यांच अतिरिक्तार्थे सति क्व भागवित्ति भागवित्तिका इत्यत्र गार्गी वात्स्यायन इत्यत्र प्रकृति भेदे सति च शेषः न भवति, एकशेषः न भवति इत्यर्थः। कुतः? तल्लक्षणश्चेदेव विशेषः इत्यस्य प्रकृतेऽपि अनुवृत्तेः। समीचीनम् इति एतावान् विषयः एतत् सूत्रगतः वर्तते। अन्यत्तु चिन्तनाधीनं, यः यावत् चिन्तनं करिष्यति सूत्रं शास्त्रं वा तस्य तावदेव अधीने स्थास्यति। भवतु अत्रैव अद्यतनपाठस्य उपसंहारं कुर्मः। मङ्गलं मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। इति अस्माकं एकशेषप्रकरणस्य द्वितीयः पाठः प्रवृत्तः।